खड़ग प्रभा निगर विस्फुरण कथोग्रैः शूलाग्र कांति निवहे नृतो सुरानम् अवदेवशीलम् रूपम् तथैतर विचिन्त्यमतुल्यमन्यैः वीर्यम् च हन्त्रि हृतदेव पराक्रमाणाम् वैरेष्वपि प्रकटितैव दया त्वयेकम् तेनोपमा भवतु तेस्य पराक्रमस्या रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपासमरनिष्ठुरता च दृष्टा त्वयैव देवि वरदे भुवनत्रयेऽपि तैलोक्यमेतदखिलं रिपुनाशनेन जातं त्वया समरमोहनिचेति हत्वा शूलेन पाहि नो देवि पाहि खड्गेन चान्द्रिके घण्टाध्वनेन नः पाहि चापज्ञानिस्वनेन च प्राच्यां रक्ष प्रतीच्य।